श्री हरि शरणम। आप सभी को जय श्री राधे, जय श्री कृष्णा। अगर आप कर्मकांड, पूजा मंत्र विधि, स्तोत्र, व्रत कथा व सनातन धर्म से जुड़ी समस्त जानकारी प्राप्त करना चाहते हैं तो इस YouTube चैनल को अभी सब्सक्राइब करें। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं प्रथमः स्कन्धः अथ प्रथमोऽध्यायः। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञः स्वराट् तेने ब्रह्महृदाययादिकवये मुह्यन्ति यत् सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निरमत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परेरीश्वरः सद्यो हृद्यवरोध्यतेऽत्र कृतभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः नैमिषे निमिषक्षेत्रे ऋषयः शौनकादयः सत्रं स्वर्गाय लोकाय सहस्रशममाशत त एकदा तु मुनयः प्रातर्हुताग्नयः सत्कृतं सूतमासीनं पप्रच्छोरिदमादरात् ऋषयाऊचुः त्वया खलु पुराणानि सेतिहासानि चानघ आख्यातान्यप्यधीतानि धर्मशास्त्राणि अन्युत यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूता परावरविदो विदुः वेत्थ त्वं सौम्य तत्सर्वं तत्त्वतस्तदनुग्रहात् ब्रूयुः स्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत तत्र तत्राञ्जसायुष्मन् भवता यद्विनिश्चितं पुंसामेकान्ततः श्रेयस्तन्नः संसितुमर्हसि। प्रायेणाल्पायुषः सभ्यः कलावस्मिन् युगे जनाः मन्दाः सुमन्दमतयो मन्दभाग्या ह्युपद्रुताः भूरेणि भूरिकर्माणि श्रोतव्यानि विभागशः अतः साधोऽत्र यत्सारं समुद्धृत्य मनीषया ब्रूहि नः श्रद्धानानां येनात्मा सम्प्रसेदते सूत जानासि भद्रं ते भगवान् सात्वतां पतिः देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया तन्नः शुश्रूषमाणानाम् अर्हस्यङ्गानुवर्णितं यस्यावतारो भूतानां क्षेमाय च भवाय च आपन्नः संसृतिं घोरां यन्नाम विभुषो गृणन् ततः सद्यो विमुच्येत यद्विभूयति स्वयं भयं यत्पादसंश्रया सूता मुनयः प्रशमायनाः सद्यः पुनन्त्योपस्पृष्टाः स्वरध्वन्यापोऽनुसेवया को वा भगवस्तस्य पुण्यश्लोकेऽद्यकर्मणः शुद्धिकामो न शृणुयाद् यशः कलेमलापहम् तस्य कर्माण्युदाराणि परिगीतानि शौर्यभिः ब्रूहि नः श्रद्धानानां लीलया ददतः कलाः अथाख्याहि हरेर्धीमन् नवतारकथाः शुभाः लीला विदधता स्वैरामीश्वरस्यात्ममायया वयं तो नाभितृप्याम उत्तमश्लोकविक्रमे यच्छृण्वतां रसज्ञानां स्वादो पदे पदे कृतवान् किल वीर्याणि सह रामेण केशवः अतिमर्त्यानि भगवान् गुणः कपटो मानुषः
कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीना दीर्घशत्रेण कथायां संक्षरासरे कथायां सक्षणा हरेः त्वं नः सन्दर्शितो धात्रा दुस्तरं निस्थितिर्षतां कलिं सत्त्वहरं पुंसां कर्णधारैवार्णवम् ब्रूहि योगेश्वरे कृष्णे ब्रह्मणे धर्मवर्मणि स्वां काष्ठमधुनोपेते धर्माकं शरणं गतः। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने प्रथमोस्तवः श्रीकृष्णाचरणकमलार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः।